हरिप्रियास्तोत्रम्। त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां प्रत्यक्षसिद्धिदां रम्यामाद्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियां इन्दिरामिन्द्रपूज्यां च शरश्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरासनां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्रीं भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्राञ्च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्याञ्च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानाञ्च सर्वशास्त्रविचक्षणां निर्गुणां निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्था सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेव नमस्कृतां सर्वावस्थाविनिर्मुक्तां भजे नित्यं हरिप्रियां स्तोत्रमेतत्प्रभाते यः पठेत् भक्त्या युतो नरः स धनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति इति श्रीहरिप्रियास्तोत्रम्। ॐ श्रीमहालक्ष्म्यै नमः।